पितृस्तोत्रम्। अर्चिता नाम मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। मुनिकृतपितृस्तोत्रं सम्पूर्णम्। श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखामस्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च। अधिष्ठायं मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं। विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम्। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भाषयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः। यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेव सम्मूढो जानाति पुरुषोत्तमम्। स सर्वविद्भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ। एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। जय जय श्री भगवानार्पणमस्तु। हनुमत्पञ्जरैस्तोत्रम्। पञ्जरन्तु प्रवक्ष्यामि शृणु मैत्रेय आदरात्। अस्य पञ्जरस्य ऋषिः, अस्य पञ्जरस्य ऋषिः श्रीरामचन्द्र भगवानिति च छन्दोऽनुष्टुप् श्रीपञ्चवक्त्रहनुमानदेवतेति च ह्रां बीजं स्वाहा शक्तिः प्रणवो कीलकं स्मृतः। मन्त्रोक्तदेवताप्रसादसिद्ध्यर्थे विनियोगः। दीर्घया मायया युक्तैः षडङ्गैः परिकीर्तितः। रामदूतवानरमुख वायुनन्दन तथा नृसिंहमुखपूर्वकम् अञ्जनासूनुः परञ्च गरुडमुख च तथा हरिमर्कटपदं परम्। क्रोडमुखं पदं चान्तं रामकार्यधुरन्धरः। ततो अश्वमुखं चान्तं सर्वराक्षसनाशनः। सर्वे मुखशब्दान्ताः सर्वं चतुर्घ्यं तं गताः। षडङ्गे कराङ्गादयो ह्रां षट्कादिभिः संयुतं मनन्यधीः। ततो ध्यानं पठित्वा तु पूर्वोक्तमार्गतो वापि पञ्जरमारभेत्ततः। आदौ प्रणवमुच्चार्यं वन्दे हरिपदं ततः। उच्चार्य मर्कटपदं मर्कटायेति चोच्चरेत्। अग्निजायां समुच्चार्य द्वादशार्णो महाहनुः। शिरः पातु मम सदा सर्वसौख्यप्रदायकः। आदौ प्रणवमुच्चार्य कपिबीजं ततोच्चरेत्। नृसिंहबीजमुच्चार्य गरुडं च समुच्चरेत्। वराहबीजमुच्चार्य हयग्रीवं ततोच्चरेन्। नमः पदं ततोच्चार्य सपञ्चास्य महाकपेः। चतुर्दशार्णमन्त्रोऽयं मुखं पायात् सदा मम। आदौ प्रणवमुच्चार्य नमो भगवते पदम्। पञ्चवदनाय चोच्चार्य पूर्वमुखेति चोच्चरेत्। वानरं बीजमुच्चार्य कपिमुखाय चोच्चरेत्। सर्वशत्रुहरायेति महाबलाय चोच्चरेत्। अग्निजायां ततोच्चार्य सप्तत्रिंशाक्षराभिधः। कण्ठं मम सदा पातु सर्वशत्रुविनाशकः। उच्चार्य प्रणवं चादौ नमो भगवतेति च। नारसिंहमहाबीज करालपदमुच्चरेत्। नृसिंहाय पदं चोक्त्या सकलभूतप्रेत च। पिशाच्च ब्रह्मराक्षस प्रमथनाय पदं वदेत्। अग्निजायां ततोच्चार्य वसुवेदार्णको मनुः। हृदयं मे सदा पातु सर्वशत्रुविनाशकः। ॐ नमो भगवतेति पञ्चवदनाय ततः। पश्चिममुखेति चोच्चार्य गारुणं बीजमुच्चरेत्। वीरगरुणाय महाबलायेति पदं ततः। सर्वनागप्रमथनायान्ते सकलविषेति। हराय स्वाहा त्वं ततः वेदाभ्यक्षरसंयुतः। हनुमन्ममोदरं पातु सर्वरोगनिबर्हणः। ॐ नमो भगवतेति पञ्चवदनाय ततः। उत्तरमुखे चोच्चार्यं क्रोडवाग्बीजमुच्चरेत्। आदिवाराह सर्वसम्पत्प्रदाय निधिभूमि च। प्रदाय पश्चाज्वरेति रोगनिर्कन्तन स्वाहा। नाभिं पातु मम सदा सुखसौभाग्यहेतुकः। नेत्रबाणार्णको मनोः पश्चात् प्रणवमुच्चरेत्। ॐ नमो भगवते पञ्चवदनाय पदं ततः। ऊर्ध्वमुखेत्यन्ते हयबीजं ततः परम्। हयग्रीवाय सकल प्रदाय सकलेति च। जनवशीकरणाय सकलदानवान्तकाय। पश्चात्राज्ञाय स्वाहेति षट्पञ्चाशद्वर्णको मनुः। मम जानुद्वयं पातु सर्वराक्षसनाशकः। ॐ च ह्रीमित्ययं चोक्त्वा नमो भगवते ततः। ब्रह्मास्त्रसंहारकाय राक्षसकुलनाशयेति। पताकहनुमतेति मायाबीजत्रयं ततः। क्रोडास्त्रवह्निजायां तं मनुः पादद्वयं मम। ह्रां नमः पञ्चवक्त्राय नाभिधेशं सदा मम। ह्रीं नमः पञ्चवक्त्राय पादुजङ्घद्वयं मम। ह्रूं नमः पञ्चवक्त्राय पातु जानुद्वयं मम। ह्रैं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु। ह्रौं नमः पञ्चवक्त्राय कटिदेशं सदावतु। ह्रः नमः पञ्चवक्त्राय चोदरं पातु सर्वदा। ऐं नमः पञ्चवक्त्राय हृदयं पातु सर्वदा। क्लां नमः पञ्चवक्त्राय बाहुयुग्मं सदावतु। क्लीं नमः पञ्चवक्त्राय करयुग्मं सदा मम। क्लूं नमः पञ्चवक्त्राय कण्ठदेशं सदावतु। क्लैं नमः पञ्चवक्त्राय चुबुकं मे सदावतु। क्लौं नमः पञ्चवक्त्राय पादुचोष्ठद्वयं मम। क्लः नमः पञ्चवक्त्राय नेत्रयुग्मं सदावतु। रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु। ह्रीं नमः पञ्चवक्त्राय फालं पातु महाबलः। रूं नमः पञ्चवक्त्राय शिरः पायात् सदा मम। रैं नमः पञ्चवक्त्राय शिखां मम सदावतु। रौं नमः पञ्चवक्त्राय मूर्धानं पातु सर्वदा। रः नमः पञ्चवक्त्राय मुखं पातु सदा मम। श्रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु। श्रीं नमः पञ्चवक्त्राय नेत्रयुग्मं सदा मम। श्रों नमः पञ्चवक्त्राय पातु चोष्ठद्वयं मम। श्रैं नमः पञ्चवक्त्राय भ्रियुग्मं पातु सर्वदा। श्रौं नमः पञ्चवक्त्राय नासिकां पातु सर्वदा। छः नमः पञ्चवक्त्राय कण्ठं पातु कपीश्वरः। ग्लां नमः पञ्चवक्त्राय पातु वक्षस्थलं मम। ग्लीं नमः पञ्चवक्त्राय बाहुयुग्मं सदा मम। ग्लूं नमः पञ्चवक्त्राय करयुग्मं सदावतु। ग्लैं नमः पञ्चवक्त्राय मम पातु बलित्रय। ग्लौं नमः पञ्चवक्त्राय चोरदं पातु सर्वदा। ग्लह नमः पञ्चवक्त्राय नाभिं पातु सदा मम। आं नमः पञ्चवक्त्राय वानराय कटिं मम। ऐं नमः पञ्चवक्त्राय ऊरुद्युग्मं सदावतु। ॐ नमः पञ्चवक्त्राय जानुद्वन्द्वं सदा मम। ऐं नमः पञ्चवक्त्राय गुल्फद्वन्द्वं सदावतु। औं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु। अह नमः पञ्चवक्त्राय सर्वाङ्गानि सदावतु। वानरः पूर्वतः पातु दक्षिणे नरकेसरिः। प्रतीच्यां पातु गरुड उत्तरे पातु शूकरः। ऊर्ध्वं हयाननः पातु सर्वतः पातु मृत्युः। वानरः पूर्वतः पातु आग्नेयां वायुनन्दनः। दक्षिणे पातु हनूमान् निर्ऋते केसरी प्रियः। प्रतीच्यां पातु दैत्यारिः वायव्यां पातु मङ्गलः। उत्तरे रामदासस्तो निम्नं युद्धविशारदः। ऊर्ध्वे रामसखः पातु पाताले च कपीश्वरः। सर्वतः पातु पञ्चास्यः सर्वरोगविकृन्तनः। हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः। पातु प्रतीचीमक्षघ्नो उदीच्यां सागरतारकः। ऊर्ध्वं केसरी नन्दनः पातध्वस्ताद्विष्णुभक्तः। पातु मध्यप्रदेशेस्तु सर्वलङ्काविदाहकः। एवं सर्वतो मां पातु पञ्चवक्त्रः सदा कपिः। सुग्रीवसचिवः पातु मस्तकं मम सर्वदा। वायुनन्दनः फालं मे महावीरः भ्रूमध्यमम्। नेत्रे छायापहारी च पातु श्रोत्रे प्लवङ्गमः। कपोलौ कर्णमूले च पातु श्रीरामकिङ्करः। नासाग्रमञ्जनासूनुः पातु वक्त्रः हरीश्वरः। पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः। जानौ पातु महातेजाः कूर्परौ चरणायुधः। नखान्नखायुधः पातु कक्षं पातु कपीश्वरः। सीताशोकापहारी तु स्तनौ पातु निरन्तनम्। लक्ष्मणप्राणदातासौ कुक्षि पात्वनिशं मम। वक्षौ मुद्रापहारी च पातु भुजायुधः। लक्ष्मीभञ्जनः पातु पृष्ठदेशे निरन्तरम्। नाभिं च रामदासस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सन्धौ पातु शिवप्रियः। ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः। जङ्घौ पातु कपिश्रेष्ठः गुल्फो पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। अङ्गान्यामितसत्त्वाढ्यः पातु पादाङ्गुलिः सदा। सर्वाङ्गानि महाशूरः पातु मां रोमवान् सदा। भार्यां पातु महातेजः पुत्रान् पातु नखायुधः। पशून् पञ्चाननः पातु क्षेत्रं पातु कपीश्वरः। बन्धून् पातु रघुश्रेष्ठः दासः पवनसम्भवः। सीताशोकापहारी च गृहान् मम सदावतु। हनूमत्पञ्जरं यस्तु पठेद् विद्वान् विचक्षणः। स एष पुरुषश्रेष्ठो भक्तिमुक्तिं च विन्दति। कालत्रयेऽप्यकाले पठेन्मासत्रयं नरः। सर्वशत्रून् क्षणे जित्वा स्वयं च विजयी भवेत्। अर्धरात्रौ जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापज्वरनिवारणम्। अर्कवारे अश्वत्थमूले स्थित्वा पठति यः पुमान्। स पुमान् श्रियमाप्नोति संग्रामे विजयी भवेत्। अनेन मन्त्रितं चापि यः पिबेत् रोगपीडितः स नरो रोगनिर्मुक्तः सुखी भवति निश्चयः। यो नित्यं ध्यायेद्यस्तु सर्वमन्त्रविनिर्मितं तं दृष्ट्वा देवताः सर्वे नमस्यन्ति कपीश्वरम्। राक्षसास्तु पलायन्ते भूत्वा धावन्ति सर्वतः। इदं पञ्जरमज्ञात्वा यो जपन्मन्त्रनायकं न शीघ्रं फलमाप्नोति सत्यं सत्यं मयोदितं। त्रिकालम् एककालं वा पञ्जरं धारयेच्छुभं पञ्जरं विधिवज्जप्त्वा स्तोत्रैः वेदान्तसंहितैः तोषयेदञ्जनासूनुं सर्वरक्षासमर्दनम्। इतीदं पञ्जरं यस्तु पञ्चवक्त्रहनूमतः धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। श्रीपराशरसंहितायां श्रीपराशरमैत्रेयसंवादे श्रीपञ्चमुखहनुमत्पञ्जरं नाम स्तोत्रं सम्पूर्णम्। पितृस्तोत्रम्। अर्चिता नाम मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। मुनिकृतपितृस्तोत्रं सम्पूर्णम्। श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखामस्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च। अधिष्ठायं मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम्। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः। यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ। एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। जय जय श्री भगवानार्पणमस्तु। हनुमत्पञ्जरैस्तोत्रम्। पञ्जरन्तु प्रवक्ष्यामि शृणु मैत्रेय आदरात्। अस्य पञ्जरस्य ऋषिः, अस्य पञ्जरस्य ऋषिः श्रीरामचन्द्र भगवानिति च छन्दोऽनुष्टुप् श्रीपञ्चवक्त्रहनुमानदेवतेति च ह्रां बीजं स्वाहा शक्तिः प्रणवो कीलकं स्मृतः। मन्त्रोक्तदेवता प्रसादसिद्ध्यर्थे विनियोगः। दीर्घया मायया युक्तैः षडङ्गैः परिकीर्तितः। रामदूतवानरमुख वायुनन्दन तथा नृसिंहमुखपूर्वकम् अञ्जनासूनुः परञ्च गरुडमुख च तथा हरिमर्कटपदं परम् क्रोडमुखं पदं चान्तं रामकार्यधुरन्धरः ततो अश्वमुखं चान्तं सर्वराक्षसनाशनः। सर्वे मुखशब्दान्ताः सर्वं चतुर्घ्यं तं गताः। षडङ्गे कराङ्गादयो ह्रां षट्कादिभिः संयुतं मनन्यधीः। ततो ध्यानं पठित्वा तु पूर्वोक्तमार्गतो वापि पञ्जरमारभेत्ततः। आदौ प्रणवमुच्चार्यं वन्दे हरिपदं ततः। उच्चार्यमर्कटपदं मर्कटायेति चोच्चरेत्। अग्निजायां समुच्चार्य द्वादशार्णो महाहनुः। शिरः पातु मम सदा सर्वसौख्यप्रदायकः। आदौ प्रणवमुच्चार्य कपिबीजं ततोच्चरेत्। नृसिंहबीजमुच्चार्य गरुडं च समुच्चरेत्। वराहबीजमुच्चार्य हयग्रीवं ततोच्चरेन्। नमः पदं ततोच्चार्य सपञ्चास्य महाकपेः। चतुर्दशार्णमन्त्रोऽयं मुखं पायात् सदा मम। आदौ प्रणवमुच्चार्य नमो भगवते पदम्। पञ्चवदनाय चोच्चार्य पूर्वमुखेति चोच्चरेत्। वानरं बीजमुच्चार्य कपिमुखाय चोच्चरेत्। सर्वशत्रुहरायेति महाबलाय चोच्चरेत्। अग्निजायां ततोच्चार्य सप्तत्रिंशाक्षराभिधः। कण्ठं मम सदा पातु सर्वशत्रुविनाशकः। उच्चार्य प्रणवं चादौ नमो भगवतेति च। नारसिंहमहाबीज करालपदमुच्चरेत्। नृसिंहाय पदं चोक्त्या सकलभूतप्रेत च। पिशाच्च ब्रह्मराक्षस प्रमथनाय पदं वदेत्। अग्निजायां ततोच्चार्य वसुवेदार्णको मनुः। हृदयं मे सदा पातु सर्वशत्रुविनाशकः। ॐ नमो भगवतेति पञ्चवदनाय ततः। पश्चिममुखेति चोच्चार्य गारुणं बीजमुच्चरेत्। वीरगरुणाय महाबलायेति पदं ततः। सर्वनागप्रमथनायान्ते सकलविषेति। हराय स्वाहा त्वं ततः वेदाभ्यक्षरसंयुतः। हनुमन्ममोदरं पातु सर्वरोगनिबर्हणः। ॐ नमो भगवतेति पञ्चवदनाय ततः। उत्तरमुखे चोच्चार्यं क्रोडवाग्बीजमुच्चरेत्। आदिवाराह सर्वसम्पत्प्रदाय निधिभूमि च। प्रदाय पश्चाज्वरेति रोगनिर्कन्तन स्वाहा। नाभिं पातु मम सदा सुखसौभाग्यहेतुकः। नेत्रबाणार्णको मनोः पश्चात् प्रणवमुच्चरेत्। ॐ नमो भगवते पञ्चवदनाय पदं ततः। ऊर्ध्वमुखेत्यन्ते हयबीजं ततः परम्। हयग्रीवाय सकल प्रदाय सकलेति च। जनवशीकरणाय सकलदानवान्तकाय। पश्चात्प्राज्ञाय स्वाहेति षट्पञ्चाशद्वर्णको मनुः। मम जानुद्वयं पातु सर्वराक्षसनाशकः। ॐ च ह्रीमित्ययं चोक्त्वा नमो भगवते ततः। ब्रह्मास्त्रसंहारकाय राक्षसकुलनाशयेति। पताकहनुमतेति मायाबीजत्रयं ततः। क्रोडास्त्रवह्निजायां तं मनुः पादद्वयं मम। ह्रां नमः पञ्चवक्त्राय नाभिधेशं सदा मम। ह्रीं नमः पञ्चवक्त्राय पादुजङ्घद्वयं मम। ह्रूं नमः पञ्चवक्त्राय पातु जानुद्वयं मम। ह्रैं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु। ह्रौं नमः पञ्चवक्त्राय कटिदेशं सदावतु। ह्रः नमः पञ्चवक्त्राय चोदरं पातु सर्वदा। ऐं नमः पञ्चवक्त्राय हृदयं पातु सर्वदा। क्लां नमः पञ्चवक्त्राय बाहुयुग्मं सदावतु। क्लीं नमः पञ्चवक्त्राय करयुग्मं सदा मम। क्लों नमः पञ्चवक्त्राय कण्ठदेशं सदावतु। क्लैं नमः पञ्चवक्त्राय चुबुकं मे सदावतु। क्लौं नमः पञ्चवक्त्राय पादुचोष्ठद्वयं मम। क्लः नमः पञ्चवक्त्राय नेत्रयुग्मं सदावतु। रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु। ह्रीं नमः पञ्चवक्त्राय फालं पातु महाबलः। रों नमः पञ्चवक्त्राय शिरः पायात् सदा मम। रैं नमः पञ्चवक्त्राय शिखां मम सदावतु। रौं नमः पञ्चवक्त्राय मूर्धानं पातु सर्वदा। रः नमः पञ्चवक्त्राय मुखं पातु सदा मम। श्रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु। श्रीं नमः पञ्चवक्त्राय नेत्रयुग्मं सदा मम। श्रों नमः पञ्चवक्त्राय पातु चोष्ठद्वयं मम। श्रैं नमः पञ्चवक्त्राय भ्रियुग्मं पातु सर्वदा। श्रौं नमः पञ्चवक्त्राय नासिकां पातु सर्वदा। छः नमः पञ्चवक्त्राय कण्ठं पातु कपीश्वरः। ग्लां नमः पञ्चवक्त्राय पातु वक्षस्थलं मम। ग्लीं नमः पञ्चवक्त्राय बाहुयुग्मं सदा मम। ग्लूं नमः पञ्चवक्त्राय करयुग्मं सदावतु। ग्लैं नमः पञ्चवक्त्राय मम पातु बलित्रय। ग्लौं नमः पञ्चवक्त्राय चोरदं पातु सर्वदा। ग्लः नमः पञ्चवक्त्राय नाभिं पातु सदा मम। आं नमः पञ्चवक्त्राय वानराय कटिं मम। ऐं नमः पञ्चवक्त्राय ऊरुद्युग्मं सदावतु। ॐ नमः पञ्चवक्त्राय जानुद्वन्द्वं सदा मम। ऐं नमः पञ्चवक्त्राय गुल्फद्वन्द्वं सदावतु। औं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु। अह नमः पञ्चवक्त्राय सर्वाङ्गानि सदावतु। वानरः पूर्वतः पातु दक्षिणे नरकेसरिः। प्रतीच्यां पातु गरुड उत्तरे पातु शूकरः। ऊर्ध्वं हयाननः पातु सर्वतः पातु मृत्युः। वानरः पूर्वतः पातु आग्नेयां वायुनन्दनः। दक्षिणे पातु हनूमान् निर्ऋते केसरी प्रियः। प्रतीच्यां पातु दैत्यारिः वायव्यां पातु मङ्गलः। उत्तरे रामदासस्तो निम्नं युद्धविशारदः। ऊर्ध्वे रामसखः पातु पाताले च कपीश्वरः। सर्वतः पातु पञ्चास्यः सर्वरोगविकृन्तनः। हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः। पातु प्रतीचीमक्षघ्नो उदीच्यां सागरतारकः। ऊर्ध्वं केसरी नन्दनः पातध्वस्ताद्विष्णुभक्तः। पातु मध्यप्रदेशेस्तु सर्वलङ्काविदाहकः। एवं सर्वतो मां पातु पञ्चवक्त्रः सदा कपिः। सुग्रीवसचिवः पातु मस्तकं मम सर्वदा। वायुनन्दनः फालं मे महावीरः भ्रूमध्यमम्। नेत्रे छायापहारी च पातु श्रोत्रे प्लवङ्गमः। कपोलौ कर्णमूले च पातु श्रीरामकिङ्करः। नासाग्रमञ्जनासूनुः पातु वक्त्रः हरीश्वरः। पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः। जानौ पातु महातेजाः कूर्परौ चरणायुधः। नखान्नखायुधः पातु कक्षं पातु कपीश्वरः। सीताशोकापहारी तु स्तनौ पातु निरन्तनम्। लक्ष्मणप्राणदातासौ कुक्षि पात्वनिशं मम। वक्षौ मुद्रापहारी च पातु भुजायुधः। लक्ष्मीभञ्जनः पातु पृष्ठदेशे निरन्तरम्। नाभिं च रामदासस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सन्धौ पातु शिवप्रियः। ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः। जङ्घौ पातु कपिश्रेष्ठः गुल्फो पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। अङ्गान्यामितसत्त्वाढ्यः पातु पादाङ्गुलिः सदा। सर्वाङ्गानि महाशूरः पातु मां रोमवान् सदा। भार्यां पातु महातेजः पुत्रान् पातु नखायुधः। पशून् पञ्चाननः पातु क्षेत्रं पातु कपीश्वरः। बन्धून् पातु रघुश्रेष्ठः दासः पवनसम्भवः। शीताशोकापहारी च गृहान् मम सदावतु। हनूमत्पञ्जरं यस्तु पठेद् विद्वान् विचक्षणः। स एष पुरुषश्रेष्ठो भक्तिमुक्तिं च विन्दति। कालत्रयेऽप्यकाले पठेन्मासत्रयं नरः। सर्वशत्रून् क्षणे जित्वा स्वयं च विजयी भवेत्। अर्धरात्रौ जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापज्वरनिवारणम्। अर्कवारे अश्वत्थमूले स्थित्वा पठति यः पुमान्। स पुमान् श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। अनेन मन्त्रितं चापि यः पिबेत् रोगपीडितः। स नरो रोगनिर्मुक्तः सुखी भवति निश्चयः। यो नित्यं ध्यायेद्यस्तु सर्वमन्त्रविनिर्मितं। तं दृष्ट्वा देवताः सर्वे नमस्यन्ति कपीश्वरम्। राक्षसास्तु पलायन्ते भूत्वा धावन्ति सर्वतः। इदं पञ्जरमज्ञात्वा यो जपन्मन्त्रनायकं। न शीघ्रं फलमाप्नोति सत्यं सत्यं मयोदितं। त्रिकालम् एककालं वा पञ्जरं धारयेच्छुभम्। पञ्जरं विधिवज्जप्त्वा स्तोत्रैः वेदान्तसंहितैः। तोषयेदञ्जनाशूनुं सर्वरक्षासमर्दनम्। इतीदं पञ्जरं यस्तु पञ्चवक्त्रहनूमतः। धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। श्रीपराशरसंहितायां श्रीपराशरमैत्रेयसंवादे श्रीपञ्चमुखहनुमत्पञ्जरं नाम स्तोत्रं सम्पूर्णम्। पितृस्तोत्रम्। अर्चिता नाम मूर्तानां पितॄणां दीप्ततेजसां। नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा। सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा। तान् नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि। नक्षत्राणां ग्रहाणां च वायवग्नयोर्नभस्तथा। द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान्। अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च। योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु। स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा। नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। मुनिकृतपितृस्तोत्रं सम्पूर्णम्। श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। पुरुषोत्तमयोगः। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च। अधिष्ठायं मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं। विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम्। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः। यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः। यस्माक्षरमतीतोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेव सम्मूढो जानाति पुरुषोत्तमम्। स सर्वविद्भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ। एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। एतद्बुद्धा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। जय जय श्री भगवानार्पणमस्तु। हनुमत्पञ्जरैस्तोत्रम्। पञ्जरन्तु प्रवक्ष्यामि शृणु मैत्रेय आदरात्। अस्य पञ्जरस्य ऋषिः, अस्य पञ्जरस्य ऋषिः श्रीरामचन्द्र भगवानिति च छन्दोऽनुष्टुप् श्रीपञ्चवक्त्रहनुमानदेवतेति च ह्रां बीजं स्वाहा शक्तिः प्रणवो कीलकं स्मृतः। मन्त्रोक्तदेवताप्रसादसिद्ध्यर्थे विनियोगः। दीर्घया मायया युक्तैः षडङ्गैः परिकीर्तितः रामदूतवानरमुख वायुनन्दन तथा नृसिंहमुखपूर्वकम् अञ्जनासूनुः परञ्च गरुडमुख च तथा हरिमर्कटपदं परम् क्रोडमुखं पदं चान्तं रामकार्यधुरन्धरः ततो अश्वमुखं चान्तं सर्वराक्षसनाशनः। सर्वे मुखशब्दान्ताः सर्वं चतुर्घ्यं तं गताः षडङ्गे कराङ्गादयो ह्रां षट्कादिभिः संयुतम् मनन्यधीः। ततो ध्यानं पठित्वा तु पूर्वोक्तमार्गतो वापि पञ्जरमारभेत्ततः। आदौ प्रणवमुच्चार्यं वन्दे हरिपदं ततः उच्चार्यमर्कटपदं मर्कटायेति चोच्चरेत्। अग्निजायां समुच्चार्य द्वादशार्णो महाहनुः शिरः पातु मम सदा सर्वसौख्यप्रदायकः। आदौ प्रणवमुच्चार्य कपिबीजं ततोच्चरेत् नृसिंहबीजमुच्चार्य गरुडं च समुच्चरेत्। वराहबीजमुच्चार्य हयग्रीवं ततोच्चरेन् नमः पदं ततोच्चार्य सपञ्चास्य महाकपेः। चतुर्दशार्णमन्त्रोऽयं मुखं पायात् सदा मम। आदौ प्रणवमुच्चार्य नमो भगवते पदम् पञ्चवदनाय चोच्चार्य पूर्वमुखेति चोच्चरेत्। वानरं बीजमुच्चार्य कपिमुखाय चोच्चरेत्। सर्वशत्रुहरायेति महाबलाय चोच्चरेत्। अग्निजायां ततोच्चार्य सप्तत्रिंशाक्षराभिधः कण्ठं मम सदा पातु सर्वशत्रुविनाशकः। उच्चार्य प्रणवं चादौ नमो भगवतेति च नारसिंहमहाबीज करालपदमुच्चरेत्। नृसिंहाय पदं चोक्त्या सकलभूतप्रेत च पिशाच्च ब्रह्मराक्षस प्रमथनाय पदं वदेत्। अग्निजायां ततोच्चार्य वसुवेदार्णको मनुः हृदयं मे सदा पातु सर्वशत्रुविनाशकः। ॐ नमो भगवतेति पञ्चवदनाय ततः पश्चिममुखेति चोच्चार्य गारुणं बीजमुच्चरेत्। वीरगरुडाय महाबलायेति पदं ततः सर्वनागप्रमथनायान्ते सकलविषेति हराय स्वाहा त्वं ततः वेदाभ्यक्षरसंयुतः। हनुमन्ममोदरं पातु सर्वरोगनिबर्हणः। ॐ नमो भगवतेति पञ्चवदनाय ततः उत्तरमुखे चोच्चार्यं क्रोडवाग्बीजमुच्चरेत्। आदिवाराह सर्वसम्पत्प्रदाय निधिभूमि च प्रदाय पश्चाज्वरेति रोगनिर्कन्तन स्वाहा। नाभिं पातु मम सदा सुखसौभाग्यहेतुकः। नेत्रबाणार्णको मनोः पश्चात् प्रणवमुच्चरेत्। ॐ नमो भगवते पञ्चवदनाय पदं ततः ऊर्ध्वमुखेत्यन्ते हयबीजं ततः परम् हयग्रीवाय सकल प्रदाय सकलेति च। जनवशीकरणाय सकलदानवान्तकाय पश्चात्राज्ञाय स्वाहेति 56वर्णको मनुः। मम जानुद्वयं पातु सर्वराक्षसनाशकः। ॐ च ह्रीमित्ययं चोक्त्वा नमो भगवते ततः। ब्रह्मास्त्रसंहारकाय राक्षसकुलनाशयेति पताकहनुमतेति मायाबीजत्रयं ततः। क्रोडास्त्रवह्निजायां तं मनुः पादद्वयं मम। ह्रां नमः पञ्चवक्त्राय नाभिधेशं सदा मम। ह्रीं नमः पञ्चवक्त्राय पादुजङ्घद्वयं मम। ह्रूं नमः पञ्चवक्त्राय पातु जानुद्वयं मम। ह्रैं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु। ह्रौं नमः पञ्चवक्त्राय कटिदेशं सदावतु। ह्रः नमः पञ्चवक्त्राय चोदरं पातु सर्वदा। ऐं नमः पञ्चवक्त्राय हृदयं पातु सर्वदा। क्लां नमः पञ्चवक्त्राय बाहुयुग्मं सदावतु। क्लीं नमः पञ्चवक्त्राय करयुग्मं सदा मम। क्लूं नमः पञ्चवक्त्राय कण्ठदेशं सदावतु। क्लैं नमः पञ्चवक्त्राय चुबुकं मे सदावतु। क्लौं नमः पञ्चवक्त्राय पादुचोष्ठद्वयं मम। क्लः नमः पञ्चवक्त्राय नेत्रयुग्मं सदावतु। रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु। ह्रीं नमः पञ्चवक्त्राय फालं पातु महाबलः। रूं नमः पञ्चवक्त्राय शिरः पायात् सदा मम। रैं नमः पञ्चवक्त्राय शिखां मम सदावतु। रौं नमः पञ्चवक्त्राय मूर्धानं पातु सर्वदा। रः नमः पञ्चवक्त्राय मुखं पातु सदा मम। श्रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु। श्रीं नमः पञ्चवक्त्राय नेत्रयुग्मं सदा मम। श्रों नमः पञ्चवक्त्राय पातु चोष्ठद्वयं मम। श्रैं नमः पञ्चवक्त्राय भ्रियुग्मं पातु सर्वदा। श्रौं नमः पञ्चवक्त्राय नासिकां पातु सर्वदा। छः नमः पञ्चवक्त्राय कण्ठं पातु कपीश्वरः। ग्लां नमः पञ्चवक्त्राय पातु वक्षस्थलं मम। ग्लीं नमः पञ्चवक्त्राय बाहुयुग्मं सदा मम। ग्लूं नमः पञ्चवक्त्राय करयुग्मं सदावतु। ग्लैं नमः पञ्चवक्त्राय मम पातु बलित्रय। ग्लौं नमः पञ्चवक्त्राय चोरदं पातु सर्वदा। ग्लः नमः पञ्चवक्त्राय नाभिं पातु सदा मम। आं नमः पञ्चवक्त्राय वानराय कटिं मम। ऐं नमः पञ्चवक्त्राय ऊरुद्युग्मं सदावतु। ॐ नमः पञ्चवक्त्राय जानुद्वन्द्वं सदा मम। ऐं नमः पञ्चवक्त्राय गुल्फद्वन्द्वं सदावतु। औं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु। अह नमः पञ्चवक्त्राय सर्वाङ्गानि सदावतु। वानरः पूर्वतः पातु दक्षिणे नरकेसरिः। प्रतीच्यां पातु गरुड उत्तरे पातु शूकरः। ऊर्ध्वं हयाननः पातु सर्वतः पातु मृत्युः। वानरः पूर्वतः पातु आग्नेयां वायुनन्दनः। दक्षिणे पातु हनूमान् निर्ऋते केसरी प्रियः। प्रतीच्यां पातु दैत्यारिः वायव्यां पातु मङ्गलः। उत्तरे रामदासस्तो निम्नं युद्धविशारदः। ऊर्ध्वे रामसखः पातु पाताले च कपीश्वरः। सर्वतः पातु पञ्चास्यः सर्वरोगविकृन्तनः। हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः। पातु प्रतीचीमक्षघ्नो उदीच्यां सागरतारकः। ऊर्ध्वं केसरी नन्दनः पातध्वस्ताद्विष्णुभक्तः। पातु मध्यप्रदेशेस्तु सर्वलङ्काविदाहकः। एवं सर्वतो मां पातु पञ्चवक्त्रः सदा कपिः। सुग्रीवसचिवः पातु मस्तकं मम सर्वदा। वायुनन्दनः फालं मे महावीरः भ्रूमध्यमम्। नेत्रे छायापहारी च पातु श्रोत्रे प्लवङ्गमः। कपोलौ कर्णमूले च पातु श्रीरामकिङ्करः। नासाग्रमञ्जनासूनुः पातु वक्त्रः हरीश्वरः। पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः। जानौ पातु महातेजाः कूर्परौ चरणायुधः। नखान्नखायुधः पातु कक्षं पातु कपीश्वरः। सीताशोकापहारी तु स्तनौ पातु निरन्तनम्। लक्ष्मणप्राणदातासौ कुक्षि पात्वनिशं मम। वक्षौ मुद्रापहारी च पातु भुजायुधः। लक्ष्मीभञ्जनः पातु पृष्ठदेशे निरन्तरम्। नाभिं च रामदासस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सन्धौ पातु शिवप्रियः। ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः। जङ्घौ पातु कपिश्रेष्ठः गुल्फो पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। अङ्गान्यामितसत्त्वाढ्यः पातु पादाङ्गुलिः सदा। सर्वाङ्गानि महाशूरः पातु मां रोमवान् सदा। भार्यां पातु महातेजः पुत्रान् पातु नखायुधः। पशून् पञ्चाननः पातु क्षेत्रं पातु कपीश्वरः। बन्धून् पातु रघुश्रेष्ठः दासः पवनसम्भवः। सीताशोकापहारी च गृहान् मम सदावतु। हनुमत्पञ्जरं यस्तु पठेद् विद्वान् विचक्षणः। स एष पुरुषश्रेष्ठो भक्तिमुक्तिं च विन्दति। कालत्रयेऽप्यकाले पठेन्मासत्रयं नरः। सर्वशत्रून् क्षणे जित्वा स्वयं च विजयी भवेत्। अर्धरात्रौ जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापज्वरनिवारणम्। अर्कवारे अश्वत्थमूले स्थित्वा पठति यः पुमान्। स पुमान् श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। अनेन मन्त्रितं चापि यः पिबेत् रोगपीडितः। स नरो रोगनिर्मुक्तः सुखी भवति निश्चयः। यो नित्यं ध्यायेद्यस्तु सर्वमन्त्रविनिर्मितं। तं दृष्ट्वा देवताः सर्वे नमस्यन्ति कपीश्वरम्। राक्षसास्तु पलायन्ते भूत्वा धावन्ति सर्वतः। इदं पञ्जरमज्ञात्वा यो जपन्मन्त्रनायकं। न शीघ्रं फलमाप्नोति सत्यं सत्यं मयोदितं। त्रिकालम् एककालं वा पञ्जरं धारयेच्छुभम्। पञ्जरं विधिवज्जप्त्वा स्तोत्रैः वेदान्तसंहितैः। तोषयेदञ्जनासूनुं सर्वरक्षासमर्दनम्। इतीदं पञ्जरं यस्तु पञ्चवक्त्रहनूमतः। धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। श्रीपराशरसंहितायां श्रीपराशरमैत्रेयसंवादे श्रीपञ्चमुखहनुमत्पञ्जरं नाम स्तोत्रं सम्पूर्णम्।